लीलानद्धस्थापितलुप्ताखिललोकान् लोकातीतैर्योगिभिरन्तश्चिरमृग्यां बालादित्यश्रेणिसमानद्युतिपुञ्जां गौरीमम्बामम्बुरुहाक्षि मामीडे। प्रत्याहारध्यानसमाधिस्थिति भाजां नित्यं चित्ते न्यूवृतिकाष्ठां तनयन्ती सत्यज्ञानानन्दमयीं तां तनुरूपां गौरीमम्बामम्बुरुहाक्षि मामीडे। चन्द्रापीडानन्दितमन्दस्मितवक्त्रां चन्द्रापीडालङ्कृतनीलानखभारां इन्द्रोपेन्द्राद्यर्चितपादाम्बुजयुग्मां गौरीमम्बामम्बुरुहाक्षि मामीडे। आदिक्षान्तामक्षरमूर्त्या विलसन्तीं भूते भूते भूतकदम्ब प्रसवित्रीं शब्दब्रह्मानन्दमयीं तां तटिलाभां गौरीमम्बामम्बुरुहाक्षि मामीडे। मूलाधारादुत्थितवीथ्या विधिरन्ध्रं सौरं चान्द्रं व्याप्य विहारज्वलिताङ्गीं येयं सूक्ष्मात् सूक्ष्मतनुस्तां सुखरूपां गौरीमम्बामम्बुरुहाक्षि मामीडे। नित्यः शुद्धो निष्कल एको जगदीशः साक्षी यस्याः सर्गविधौ संहरणे च विश्वत्राणक्रीडनलोलां शिवपत्नीं गौरीमम्बामम्बुरुहाक्षि मामीडे। यस्याः कुक्षौ लीलमखण्डं जगदण्डं भूयो भूयः प्रादुर्भूदुत्थितमेव पत्या सार्धं तां रजदाद्रौ विहरन्तीं गौरीमम्बामम्बुरुहाक्षि मामीडे। यस्यामोतं प्रोतमशेषं मणिमाला सूत्रे यद्वत् क्वापि चरं चाप्यचरं च तामाध्यात्मज्ञानपदौ व्यागमनीयां गौरीमम्बामम्बुरुहाक्षि मामीडे। नानाकारैः शक्तिकदम्बैर्भुवनानि व्याप्य स्वैरं क्रीडति येयं स्वयमेका कल्याणीं तां कल्पलतामानति भाजां गौरीमम्बामम्बुरुहाक्षि मामीडे। आशापाशक्लेशविनाशं विदधानां पादाम्भोजध्यानपराणां पुरुषाणाम् ईशामीशार्धाङ्गहरां ताम् अभिरामां गौरीमम्बामम्बुरुहाक्षि मामीडे। गौरीमम्बामम्बुरुहाक्षि मामीडे। प्रातःकाले भावविशुद्धः प्रणिधानात्। भक्त्या नित्यं जल्पति गौरीदशकं यः। वाचां सिद्धिं सम्पदमग्र्यां शिवभक्तिं तस्यावश्यः पर्वतपुत्री विदधाति। तस्यावश्यः पर्वतपुत्री विदधाति। ಶ್ರೀ ಶಂಕರಾಚಾರ್ಯ ವಿರಚಿತ ಗೌರಿ ದಶಕ. ಜಗದ್ಗುರುಗಳ ಸ್ಮರಣೆಯೊಂದಿಗೆ ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರಗಳು. ಇವತ್ತು ಗೌರಿ ದಶಕವನ್ನು ಅಭ್ಯಾಸ ಮಾಡಿದ್ದೀವಿ. ಇದು ಸುಲಭವಾದ ರಾಗಧಾಟಿಯಲ್ಲಿ ತಾಳದೊಂದಿಗೆ ಇರುವುದರಿಂದ ಭಜನೆ ಹೇಳುವಾಗ ಕೂಡ ಹಾಡಬಹುದು, ಗೌರಿಯ ಅರ್ಚನೆ ಕೂಡ ಮಾಡಬಹುದು. ಪರಮಪೂಜ್ಯ ಶಂಕರಾಚಾರ್ಯ ರಚನೆ. ಶ್ರದ್ಧೆ ಭಕ್ತಿಯಿಂದ ಹಾಡಿ ಗೌರಿ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗುವಂತಹ ಸ್ತೋತ್ರವಾಗಿದೆ. ನಮಸ್ಕಾರ.